गुर्वष्टोत्तरशतनामाबलिः ॐ गुरवे नमः ॐ नमः ॐ गोप्त्रे नमः ॐ गोचरा नमः ॐ गोपतिप्रिया नमः ॐ गुणिने नमः ॐ गुणवतां श्रेष्ठाय नमः ॐ गुरूणां गुरवे नमः अव्यय जनमः वं जयत्रे नमः वं जयन्तजनमः वं जयदा जनमः वं जीवाजनमः अनन्तजनमः वाम जयावहजनमः ॐ आङ्गेरसजनमः मध्वरासक्ता जनमः वं विविक्ता जनमः वोम अद्वरकृत पराज नमह वोम वाजस्पति जे नमह वोम वशिने नमः वोम वस्या जनमः वोम वरिष्ठा जनमः <s1> वोम वाग्वि तक्षणा जनमः वोम चित्त शुद्धि करा जनमः वोम श्री मते नमः वोम जयत्रा जनमः वाम चित्रशिखण्डजाय नमः वाम बृहद्रथाय नमः वाम बृहत्भाणवे नमः वाम बृहस्पतये नमः वाम अभिष्टदाज नमः वाम सुराचार्यय नमः वाम सुराराध्याय नमः वाम सुराकार्यहितंकराय नमः वाम घीरवानपोशकाय नमः ओम धन्याय नमः ओम गीष्पतये नमः ओम गिरीशाय नमः ओम अनघाय नमः ओम धीवराय नमः ओम धिषणाय नमः ओम दिव्यभूषणाय नमः ओम देवपूजिताय नमः ओम धनुर्धराय नमः ओम दैत्यहंत्रे नमः ओं दयासारा जनमः वो दयाकरजनमः ॐ दारिद्र्यनाशकजनमः नमः धन्याजनमः वं नमः ॐ देवाय नमः देवजनमः वो नमः वो हरजे नमः वम आंगी रसापद समजता जनमहं वम आंगी रसकुलोत भवा जनमहं वम सिंधु देशा धिपा जनमहं वम श्रीमते नमः वम स्वर्णखा जनमहं वम चतुर भुजा जनमहं वम हेवांग गदा जनमहं वम हेमवपुषे नमहं ओं हेमभूषण भूषिता जनमुष्यनाथ जनमुष्यगमणिमंडनमंडिता जनम ओम काशपुष्पनाभाजन ओम कलिदोष निवारका जनम ओं इंद्रादेव जनम ओम असमान बला असमनबलाज ॐ सत्त्वगुणसम्पत्विभावसभे नमः ॐ भूस्वराभीष्टदा जनमः ॐ भूरियशसे नमः ॐ पुण्यविवर्धनजनमः ॐ धर्मरूपा जनमः ॐ धनाध्यक्ष जनमः ॐ धनदा जनमः वो धर्मपालनजनम ॐ सर्ववेदार्थतत्त्वज्ञ जनमः ॐ नमः ॐ सर्वपापप्रशमनजनमः ॐ स्वमतानुगतावरा जनमः नमः ॐक्षराजमार्गप्रचारकजनमं सदानन्दजनमं नमः ं सत्यसङ्कल्पमानसा जनमः ॐ सर्वागमज्ञा जनमः ॐ सर्वज्ञा जनमः ॐ सर्ववेदान्तविध्वरा जनम ॐ ब्रह्मपुत्रा जनम ॐ ब्राह्मणेश जनमः ॐ ब्रह्मविद्याविशारदा जनमः ॐ समानाधिकनिर्मुक्ता जनमः वाम सर्वलोकवशं वदा जनमः वाम सुरासुर गंधर्व वंदिता जनमः वाम सत्य भाषणा जनमः वाम बृहस्पत जे नमः वाम सुराचार्य जनमः वाम दयावते नमः वाम शुभ लक्षणा जनमः वाम लोकत्रय गुरवे नमः वाम श्रीमते नमः ॐ सर्वगाजनमः वो सर्वतो विभवे नमः ॐ सर्वेशा जनमः वं सर्वदा तुष्टा जनमः वों सर्वगाजनमः ॐ सर्वपूजिता जनमः श्रीगुर्वष्टोत्तरशतनामावलिः सम्पूर्णम् बृहस्पत्यष्टोत्तरशतनामस्तोत्रम् गुरुर्गुणवरो गोप्ता गोचरो गोपतिप्रियः गुणिगुणवतां श्रेष्ठः गुरूणां गुरुरव्ययः गुरु जेता जयन्तो जयतो जीवोऽनन्तो जया वह आङ्गीरसोऽध्वरासक्तः तोध्वरकृत्परः वाचस्पतिर्वशी वश्य वरिष्ठो वाग्विचक्षणः चित्तशुद्धिकर श्रीमान् चैत्रश्चित्र शिखण्डिजः बृहद्रथो बृहद्भाणुर्बृहस्पतिरभीष्टदः सुराचार्य सुराराध्य सुरकार्यहितङ्करः गीर्वाणपोषको धन्यो गीष्पतिर्गिरिशोधनः धीवरोधिषणो दिव्यभूषणो देवपूजितः धनुर्धरो दीत्यहन्ता दयासारो दयाकरः दारिद्र्यनाशको धन्यो दक्षिणायनसम्भवः धनुर्मीनाधिपो देवो धनुर्भानधरो हरिः आङ्गिरसाब्धसञ्जात आङ्गी रसकुलोद्भवः सिन्धुदेशाधिपोधीमान् स्वर्णखश्च चतुर्भुजः हेमाङ्गदो हेम बपुर् हे भूषितः पुण्यनाथः पुण्यरागो मणिमण्डनमण्डितः मण्डितः काशपुष्पसमानाबः कलिदोषनिवारकः इन्द्रादिदेवो देवेशो देवताभीष्टदायकः असमानबलसत्त्वगुणसम्पत्विभावसुः भूसुराभीष्टदो भूरि यशः पुण्यविवर्धनः धर्मरूपो धनाध्यक्षो धनधो धर्मपालनः सर्ववेदार्थतत्त्वज्ञो सर्वापद्विनिवारकः सर्वपापप्रशमनस्वमतानुगतावरः ऋग्वेदपारगो ऋक्षराशिमार्गप्रचारकः सदानन्दस्सत्यसन्धस्सत्यसङ्कल्पमानसः सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः ब्रह्मपुत्रो ब्राह्मणेश ब्रह्मविद्याविशारदः समानाधिगनिर्मुक्तः सर्वलोकवशङ्करः ससुरासुरगन्धर्ववन्दितः सत्यभाषणः बृहस्पतिस्सुराचार्योदयावान् शुभलक्षणः लोकद्रज सर्वगः सर्वतो विभुः सर्वेशः सर्वधातुष्टः सर्वगः सर्वपूजितः श्री गुर्वष्टोत्तरशतनामाबलिः ॐ गुरवे नमः ॐ नमः ॐ गोप्त्रे नमः ॐ गोचरा नमः ॐ गोपतिप्रिया नमः ॐ गुणिने नमः ॐ गुणवतां श्रेष्ठाय नमः ॐ गुरूणां गुरवे नमः ॐ नमः वं जयत्रे नमः नमः जयन्तजनमः जीवाय नमः वं जीवाजनमः नमः अनन्तजनमः वं नमः ओं आङ्गिरस नमः ओं मध्वरासक्ता नमः ओं विविक्ता नमः वोम अद्वरकृत पराज नमह वोम वाजस्पति जे नमह वोम वशिने नमः वोम वस्या जनमः वोम वरिष्ठा जनमः वोम वाग्भिक्षणा जनमः वोम चित्तशुद्धिकरा जनमः वोम श्रीमते नमः वोम जयत्रा जनमः ॐ नमः वो बृहद्रथाय नमः वो बृहद्बाणभे नमः वो बृहस्पतये नमः ॐ सुराराध्याय नमः सुराचार्यजनमः वं नमः वो सुरकार्यहितङ्करजनमो नमः

दयासाराय नमः नमः दारिद्र्यनाशकाय ं दयासारजनमः ओं दयाकरजनमः ॐ दारिद्र्यनाशकजनमः नमः धन्याजनमः ॐ नमः ॐ देवाय नमः देवाजनमः धनुर्बाणधराय नमः ॐ हरजय नमः वम आंगी रसापद समझता जनमहं वम आंगी रसकुलोत भव जनमहं सिंधु देशा धिपा जनमहं श्रीमते नमः वम स्वर्णख जनमहं वम चतुर भुजा जनमहं वम हेमांग कदा हेमवपुषे नमः ेम भूषण भूषिताजन ओं पुष्यनाथ जनमुष्यगमणिमंडनमंडिता जनम ओम काशपुष्पनाभाजन ओं कलिदोष निवारका जनम ओम इंद्रादिदेव जनम ओवताभीटदायका जनम ओसमनबला ं सत्त्वगुणसम्पत्विभावसभे नमः ॐ भूस्वराभीष्टदा जनमः ॐ भूरियशसे नमः ॐ पुण्यविवर्धनजनमः ॐ धर्मरूपजनमः वं धनाध्यक्ष जनमः वं धनदा जनमः वो धर्मपालनजनमः ं सर्ववेदार्थतत्त्वज्ञजनमः ॐ नमः ॐ सर्वपापप्रशमनजनमः ॐ स्वमतानुगतावराजनमः ॐ नमः ॐ वृक्षराजमार्गप्रचारकजनमः ॐ सदानन्दजनमः ं नमः ं सत्यसङ्कल्पमानसा जनमः ॐ सर्वागमज्ञा जनमः ॐ सर्वज्ञा जनमः ॐ सर्ववेदान्तविद्वरा जनम ॐ ब्रह्मपुत्रा जनमं ब्राह्मणेश जनमः वं ब्रह्मविद्याविशारदा जनमः ॐ समानाधिकनिर्मुक्ता जनमः वाम सर्वलोकवशं वदा जनमः वाम सुरासुर गंधर्व वंदिता जनमः वाम सत्यभाषणा जनमः वाम बृहस्पतये नमः वाम सुराचार्य जनमः वाम दयावते नमः वाम शुभलक्षणा जनमः वाम लोकत्रयगुरवे नमः वाम श्रीमते नमः ं सर्वगाजनमः सर्वतो सर्वतोविभवे नमः वों सर्वेशा जनमः वं सर्वदा तुष्टा जनमः वं सर्वगाजनमः ॐ सर्वपूजिता जनमः श्रीगुर्वष्टोत्तरशतनामावलिः सम्पूर्णम् बृहस्पत्यष्टोत्तरशतनामस्तोत्रम् गुरुर्गुणवरो गोप्ता गोचरो गोपतिप्रियः गुणिगुणवतां श्रेष्ठः गुरूणां गुरुरव्ययः गुरु जेता जयन्तो जयतो जीवोऽनन्तो जया वह आङ्गीरसोऽध्वरासक्तः विविक्तो ध्वरकृत्परः वाचस्पतिर्वशी वश्य वरिष्ठो वाग्विचक्षणः चित्तशुद्धिकर श्रीमान् चैत्रश्चित्र शिखण्डिजः बृहद्रथो बृहद्भाणुर्बृहस्पतिरभीष्टदः सुराचार्य सुराराध्य सुरकार्यहितङ्करः गीर्वाणपोषको धन्यो गीष्पतिर्गिरिशोधनः धीवरोधिषणो दिव्यभूषणो देवपूजितः धनुर्धरो दीत्यहन्ता दयासारो दयाकरः दारिद्र्यनाशको धन्यो दक्षिणायनसम्भवः धनुर्मीनाधिपो देवो धनुर्भानधरो हरिः आङ्गिरसाब्धसञ्जात आङ्गीरसकुलोद्भवः सिन्धुदेशाधिपोधीमान् स्वर्णखश्च चतुर्भुजः हेमाङ्गदो हेम बपुर् हे भूषितः पुण्यनाथः पुण्यरागो मणिमण्डनमण्डितः मण्डितः काशपुष्पसमानाबः कलिदोषनिवारकः इन्द्रादिदेवो देवेशो देवताभीष्टदायकः असमानबलसत्त्वगुणसम्पत्विभावसुः भूसुराभीष्टदो भूरि यशः पुण्यविवर्धनः धर्मरूपो धनाध्यक्षो धनधो धर्मपालनः सर्ववेदार्थतत्त्वज्ञो सर्वापद्विनिवारकः सर्वपापप्रशमनस्वमतानुगतावरः ऋग्वेदपारगो ऋक्षराशिमार्गप्रचारकः सदानन्दस्सत्यसन्धस्सत्यसङ्कल्पमानसः सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः सर्वा ब्रह्मपुत्रो ब्राह्मणेश ब्रह्मविद्याविशारदः समानाधिगनिर्मुक्तः सर्वलोकवशङ्करः ससुरासुरगन्धर्ववन्दितः सत्यभाषणः बृहस्पतिस्सुराचार्योदयावान् शुभलक्षणः लोकद्रय सर्वगः सर्वतो विभुः सर्वेशः सर्वगः सर्वपूजितः श्रीगुर्वष्टोत्तरशतनामावलिः ॐ गुरवे नमः ॐ गुणवरा नमः ॐ गोप्त्रे नमः ॐ नमः ॐ गोपतिप्रिया नमः ॐ गुणिने नमः ॐ गुणवतां श्रेष्ठा जनमः ॐ गुरूणां गुरवे नमः ं अव्ययजनमः वं जयत्रे नमः जयन्ताय नमः जयदाय नमः जयन्तजनमः जीवाय नमः वं अनन्ताय नमः अनन्तजनमः वं नमः ओं आङ्गेरसाय नमः ॐ मध्वरासक्ता नमः वं विविक्ताय नमः वोम अद्वरकृत पराज नमह वोम वाजस्पति जे नमह वोम वशिने नमः वोम वस्या जनमः वोम वरिष्ठा जनमः वोम वाग्वि तक्षणा जनमः वोम चित्त शुद्धि करा जनमः वोम श्री मते नमः वोम जयत्रा जनमः वाम चित्रशिखण्डजाय नमः वाम बृहद्रथाय नमः वाम बृहत्भाणवे नमः वाम बृहस्पतये नमः वाम अभिष्टदाज नमः वाम सुराचार्यय नमः वाम सुराराध्याय नमः वाम सुराकार्यहितंकराय नमः वाम घीरवानपोशकाय नमः ओम धन्याय नमः ओम गीष्पत जय नमः ओम गिरीशा जय नमः ओम अनघा जय नमः ओम धीवरा जय नमः ओम धिषणा नमः ओम दिव्यभूषणा जय नमः ओम देवपूजिता जय नमः ओम धनुर्धरा जय नमः ओम दैत्यहंत्रे नमः दयासाराय नमः नमः दारिद्र्यनाशकाय नमः जनमः धन्याय नमः ॐ दारिद्र्यनाशकजनमः नमः धन्याजनमः वं नमः ॐ देवाय नमः देवजनमः धनुर्बाणधराय नमः वो हरजे नमः ओम आंगे रसाब्दसंजाता जनमह ओम आंगे रसकुलोत्भव जनमह ओम सिंधु देशाधिप जनमह ओम श्रीमते नमः ओम स्वर्णख जनमह ओम चतुर्भुज जनमह ओम हेमांगदा जनमह ओम हेम वपुषे नमः हेम हेमभूषण भूषिता जनमुष्यनाथ जनमुष्यगमणिमंडनमंडिता जनम ओम काशपुष्पनाभाजन ओम कलिदोष निवारका जनम ओं इंद्रादिदेवे जनम देवताभदायक असमान असमनबला जनम ॐ सत्त्वगुणसम्पत्विभावसभे नमः ॐ भूस्वराभीष्टदा जनमः ॐ भूरियशसे नमः ॐ पुण्यविवर्धनजनमः ॐ धर्मरूपजनमः ॐ धनाध्यक्ष जनम ॐ धनदा जनमः वं धर्मपालनजनम ॐ सर्ववेदार्थतत्त्वज्ञ जनमः ॐ सर्वापत्मिनिवारकजनमः ॐ सर्वपापप्रशमनजनमः ॐ स्वमतानुगतावरा जनमः ॐग्वेदपारकजनमः ॐक्षराजमार्गप्रचारकजनमं सदानन्दजनमं सत्यसन्धजनमः ं सत्यसङ्कल्पमानसा जनमः ॐ सर्वागमज्ञा जनमः ॐ सर्वज्ञा जनमः ॐ सर्ववेदान्तविध्वरा जनम ॐ ब्रह्मपुत्रा जनम ॐ ब्राह्मणेश जनमः ॐ ब्रह्मविद्याविशारदा जनमः ॐ समानाधिकनिर्मुक्ता जनमः वाम सर्वलोकवशं वदा जनमः वाम सुरासुर गंधर्व वंदिता जनमः वाम सत्य भाषणा जनमः वाम बृहस्पत जे नमः वाम सुराचार्य जनमः वाम दयावते नमः वाम शुभ लक्षणा जनमः वाम लोकत्रय गुरवे नमः वाम श्रीमते नमः ॐ सर्वगाजनमः ॐ सर्वतो विभवे नमः ॐ सर्वेशा जनमः वं सर्वदा तुष्टा जनमः वं सर्वगाजनमः ॐ सर्वपूजिता जनमः श्रीगुर्वष्टोत्तरशतनामावलिः सम्पूर्णम् बृहस्पत्यष्टोत्तरशतनामस्तोत्रम् गुरुर्गुणवरो गोप्ता गोचरो गोपतिप्रियः गुणिगुणवतां श्रेष्ठः गुरूणां गुरुरव्ययः गुरु जेता जयन्तो जयतो जीवोऽनन्तो जया वहः आङ्गीरसोऽध्वरासक्तः क्तोरकृत्परः वाचस्पतिर्वशी वश्य वरिष्ठो वाग्विचक्षणः चित्तशुद्धिकर श्रीमान् चैत्रश्चित्र बृहद्रथो बृहद्भाणुर्बृहस्पतिरभीष्टदः सुराचार्य सुराराध्य सुरकार्यहितङ्करः गीर्वाणपोषको धन्यो गीष्पतिर्गिरिशोधनः धीवरोधिषणो दिव्यभूषणो देवपूजितः धनुर्धरो दीत्यहन्ता दयाकरः दया दारिद्र्यनाशको धन्यो दक्षिणायनसम्भवः धनुर्मीनाधिपो देवो धनुर्भानधरो हरिः आङ्गिरसाब्धसञ्जात आङ्गीरसकुलोद्भवः सिन्धुदेशाधिपो धीमान् स्वर्णखश्च चतुर्भुजः हेमाङ्गदो हेमवपुर् हेमभूषणभूषितः पुण्यनाथः पुण्यरागो मणिमण्डनमण्डितः काशपुष्पसमानाबः कलिदोषनिवारकः इन्द्रादिदेवो देवेशो देवताभीष्टदायकः असमानबलः सत्त्वगुणसम्पत्विभावसुः भूसुराभीष्टदो भूरि यशः पुण्यविवर्धनः धर्मरूपो धनाध्यक्षो धनधो धर्मपालनः सर्ववेदार्थतत्त्वज्ञो सर्वापद्विनिवारकः सर्वपापप्रशमनस्वमतानुगतावरः ऋग्वेदपारगो ऋक्षराशिमार्गप्रचारकः सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः सर्वा ब्रह्मपुत्रो ब्राह्मणेश ब्रह्मविद्याविशारदः समानाधिगनिर्मुक्तः सर्वलोकवशङ्करः ससुरासुरगन्धर्ववन्दितः सत्यभाषणः बृहस्पतिस्सुराचार्योदयावान् शुभलक्षणः लोकद्रज गुरुश्रीमान् सर्वगः सर्वतो विभुः सर्वेशः सर्वधातुष्टः सर्वगः सर्वपूजितः